ఓం శ్రీ మహాగణాధిపత శ్రీ గురుభ్యో నమ శ్రీమాత్రే నమ నృసింహ కవచం ఎంతో మహిమగల స్తోత్రం నృసింహ కవచం దీనిని భక్తితో పఠించిన విన్న సకల పాపాలు హరించబడతాయి సత్సంతానం కలుగుతుంది ఐశ్వర్యం లభిస్తుంది సర్వత్రా విజయం సిద్ధిస్తుంది ఆరోగ్యాలతో వర్ధిల్లుతారని పెద్దలు చెప్తున్నారు శుభమస్తు శ్రీ నృసింహ కవచం नृसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव सर्वमोक्षप्रदायकं ध्यात्वा नृसिंहदेवेशं हेमसिंहासनस्थितम् विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्राधिसुरमौलिस्थ स्फुरन् माणिक्यदीप्तिभिः पिराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानमुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहोमे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपिस्तम्भवासः स्तम्भवासः फालं मे रक्षितु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिर्वर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहोरसनां मम वक्त्रं पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दौ भूपर्णान्तकृत् दिव्यासोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंह पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षकुक्षिविदारणः नाभिं मे पातु नृहरी स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरुपधृक् ऊरुमनोभवः पातु जानुनी नररुपधृक् जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी शिरराज्यप्रदः पातु पादौ मेनु नु हरीश्वरः सहस्रशीर्षा पुरुषा पातु मे सर्वशस्तनम् महोग्रपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंह वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रौ मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युन्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्य संशयम् सर्वत्र जयमाप्नोति सर्वत्र भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम् भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयूकर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पटे नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेद्युत्तात्मनां नृणां कवचास्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये चुभक्षुसम्भवाः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु स तच्चाप्नोत्य गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिविभुविदितिजं क्षेपयन्तं क्षिपन्तम् క్రందం రోషయంతం దిశి దిసి సతతం సంహరంతం భరంతం వీక్షంతం వీక్షయంతం దివ్య సింహం నమామి శ్రీ బ్రహ్మాండ నమామిబ్రహ్మాండపురాణే ప్రహ్లాదోక్తం శ్రీనృసింహకచం సర్వ శ్రీకృష్ణాపణమస్